नवमोऽध्यायः ध्यानम् बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्थाम्बिशमनिशं वपुराश्रयामि राजोवाजा विचित्रमिदमाख्यादं भगवन् भवदा मम देव्याश्चरितमाहात्म्यं रिक्तबीजवधाश्रिदम् भ्रूयश्चेच्छाम्यहं श्रोतुं रिक्तबीजे निपादिदे चकारशुम्भो यत्कर्म निशुम्भश्चादिकोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपादिदे शुम्भासुरो निशुम्भश्च हदेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यथावन्निशुम्भोथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरा सन्दष्टौष्ठपुडा कृत्वा हन्तुं देवीमुपाय आजगाममहावीर्य शुम्भोऽपि निहन्तुं चण्डिकां कोपाद् कृत्वा युद्धं तु मादृभि तदो युद्धमदीवासीद् देव्या शुम्भनिशुम्भयोः शरवर्षमदीवोग्रं मेखयोरिव वर्षदो चिच्छेदास्तां शरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौखैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् सिंहं देव्यावाहनमुत्तमम् डिदेवाहने देवि क्षुरप्रेणासिमुत्तमं निशुम्भस्याशुचिच्छेद चर्मच्चाप्यष्टचन्द्रगम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेवसोऽसुर तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् को वामादो निशुम्भोध शूलं जग्राहदानवान् आयान्दं मुष्टिपादेन देवी तच्चाप्यचूर्णयद् आविद्याथगदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता तदपरशुहस्तं तम् आयान्दं दैत्यपुङ्गवम् आहत्य देवी बाणौघैः अपादयदभूतले तस्मिन्निपदिदे भूमौ निशुम्भे भीमविक्रमे प्रातर्यदीव संकृद्ध प्रययौ योद्धुमम्बिकाम् शरधस्तथात्युच्चैः गृहीतपरमायुधैः भुजैरष्टाभिरदुलै व्याप्या शेषम् बभौ मायान्दं समालोक्य देवी शङ्घमवादयद् ज्याशब्दं चा विधनुषः चकारादिव पूरयामासककुभो निजखण्डास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना तदसिंहो महानादै दे, त्याजिदेभमहामदैः पूरयामास गगनं गां तथोपदिशोदशा तदकाळीसमुत्पत्य गगनम् श्मा मदाडयद् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिदा अट्टाट्टहासमशिवं शिवदूदीचकारह तैः शब्दैरसुरास्त्रेषु शुम्भकोपं परं ययो दुरात्मं स्तिष्ठतिष्ठेदि व्याजहाराम्बिका यदा तदा जयेत्यभिहिदं देवैराकाशसंस्थितैः शुम्भेनागत्यया शक्ति मुक्ता ज्वालादिभीषणा आयान्दी वह्निकूडाभा सा निरस्तामहोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं घोरो जिदवानवनीपदे। शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वशरैरुग्रैः शतशोधसहस्रशा तदसा चण्डिका सत्तदाभिहतो भूमौ मूर्च्छितो निपपादः तदो निशुम्भसम्प्राप्य चेदनामात्तकार्मुक आजघानशरैर्देवीं काळीं केसरिणं तथा पुनश्च कृत्वा बाहूना अयुदं दनुजेश्वर चक्रायुदेन दिदिजश्चादयामास चण्डिकाम् तदो भगवती भगवतीकृथा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरीसायकांश्च तान् तदो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यथावद वैहन्तुं दैत्यसेना तस्यापदयेवाशु गदां चिच्छेदचण्डिका खड्गेन शिदधारेण स च शूलं समाददे शूलहस्तं समायान्दं निशुम्भमरार्दनं हृदि विव्याधशूलेन वेगावित्थेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्सृतो महाबलो महावीर्य तिष्ठेदि पुरुषो वदन् तस्य निष्क्रामदो देवी प्रहस्य स्वनवत्तदा शिरश्चिच्छेदखड्गेन ततो सा वपदद्भुवि तदसिंहश्चखादोऽग्रदिंष्ट्राक्षुण्णशिरोधरान् असुरां स्तां तदा काली शिवदूदि तथा परान् कौमारीशक्तिनिर्भिन्ना केचिन्निषुर्महासुरा ब्रह्माणि मन्द्रभूतेन तो निराकृता माहेश्वरी त्रिशूलेन भिन्ना पे दुस्तधापरे वाराही तुण्डखादेन केचिच्चूर्णीकृदा भुवि खण्डं खण्डं च चक्रेण वैष्णव्या वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन േിദ്വിനേശുര്ടൂതിമൃഗാധിപ്രീമാർക്കുരാണേ സാവർയേ മന്വന്ദരേ ദീമാത്മ്യേ നവമായ दशमोऽध्यायः ध्यानम् उत्तप्तहेमरुचिरां रिविचन्द्रवह्निनेत्रां धनुशरयुधाङ्गुशपाशूलं रम्यैभुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ऋषिरुवाच निशुम्भं निहदं दृष्ट्वा प्रादरं प्राणसंमिदं हन्यमानं बलं जैव शुम्भक्रुद्धो ब्रवीद्वज बलावले वा दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसेयादिमानिनी देवी वाचा एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येदा दुष्टमय्येव विसन्ध्यो मद्विभूदय ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुकैवासी तदाम्बिका देवीवाच अहं विभोत्या बहुभि इहरूपैर्यदा स्थिता तत्संहृदं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिर्वाच तदप्रवृदे युद्धं देव्याशुम्भस्य चोभयो पश्यतां सर्वदेवानां असुराणां च दारुणं शर्वर्षैषिदै तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि च दशो मुमुचेयान्यधाम्बिका विभञ्जतानि दैत्येन्द्र तत्प्रदीखातकर्तृभि मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवो ग्रहुङ्गुच्चारणादिभि ततशरसदैर्देवी आच्छादयतसोऽसुर सापि तत् कुपिता देवी धनुश्चिच्छेदच्छेष्ने धनुषि दैत्येन्द्र ददे चिच्छेदेवी चक्रेण तामप्यस्य करे स्थिताम् तद् शतचन्द्रं च भानुमद अप्यथावदतां देवीं दैत्यानामधिवेश्वर तस्यापदयेवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तै शिदैर्बाणैः चर्मचार्करामलम् अश्वांश्च पादयामास रथं सारथिना सह हताश्वसतदादैत्यछिन्नथन्वा विसारथि जग्राहमुद्गरं घोरम् अम्बिकानिधनोद्यत चिच्छेदापदतस्तस्य मुद्गरं निशिदैशरैः तथापि सोभ्यधावतां मुष्टिमुद्यम्यवेगवान् समुष्टिं पादयामास हृदये दैत्यपुङ्गवा देव्यास्तं चापि सा देवी नोरस्य ताडयद तलप्रहाराभिहदो निपपादमहीतले स दैत्यराजसहसा पुनरेव तथोत्थित उत्पत्त्य च प्रगृह्योच्चैः देवीं गगनमास्थिद तत्रापि सा निराधारा युयुधे नियुत्थं खे दैत्य चण्डिका च परस्परं चक्रदुःप्रथमं युद्धं मुनिविस्मयकारकं ततो नियुत्थं सुचिरं कृत्वा तेनाम्बिकासः उत्पात्य भ्रामयामास चिक्षेव धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यथावदुष्टात्मा चण्डिकानिधनेच्छया तमायान्दं तदो देवी। सर्वदैत्यजनेश्वरं जगत्यां पादयामास भित्वा शूलेन वक्षसि सगदासुपपादोर्व्यां देवी शूलाग्रविक्षदा चालयन् सकलां पृथ्वीं साप्तिद्वीपां सपर्वदाम् तदप्रसन्नमखिलं हदे तस्मिन् दुरात्मनि जगत्स्वास्त्यमदेवाव निर्मलं चाभवन्नभ उत्पादमेखासोल्काये प्रागासंस्ते शमं ययु सरिदो मार्गवाहिन्या तथा तदो देवगणा सर्ववि हर्षनिर्भरमानसा विभुवुर्निहदे तस्मिन् गन्धर्व जगु अवादयं तथैवान्ये न निर्दिश्चाप्सरोगणा वपु वादा सुप्रभो भू